यथा भवति वदति यत् संगणके कस्यापि प्रक्रियायाः कृते ऑपरेटिंग सिस्टम इत्यस्य आवश्यकता भवति किं भवति एतस्मिन् विषये विस्तृत रूपेण वक्तुं शक्नोति अवश्य रोहन चल वयम ऑपरेटिंग सिस्टम इत्यस्य संदर्भे सविस्तरं विचारयामः एकः प्रोग्रामः अस्ति यत् कंप्यूटर यंत्रस्य अन्य प्रोग्रामात् पारस्परिक संबंधं स्थापयितुं अस्माकं सहायं करोति ऑपरेटिंग सिस्टम विना कंप्यूटर निरर्थकः एव भवति अनेकाः ऑपरेटिंग सिस्टम उपलब्धाः सन्ति ऑपरेटिंग सिस्टम प्रयोक्ता तथा च कंप्यूटर मध्ये एक माध्यमं कार्यं करोति सर्वान् प्रोग्रामान् चालयितुं ऑपरेटिंग सिस्टम इत्यस्य आवश्यकता भवति किन्तु ऑपरेटिंग सिस्टम स्वयमेव चलति कंप्यूटर चालयन् एव ऑपरेटिंग सिस्टम स्वतः एव आरम्भं भवति ऑपरेटिंग सिस्टम इत्यस्य मुख्य कार्यमस्ति एषः कंप्यूटर नियन्त्रयति तथा च तस्य सर्वान् भागान् उचित संबंधं प्रददाति एषः उपयोगकर्ता कंप्यूटरस्य मध्ये च पारस्परिक संबंधान् सुकरं करोति एषः इनपुट आउटपुट यंत्रान् च नियन्त्रयति एषः कंप्यूटर प्रोग्राम इत्यस्य संपादन कार्यान् नियन्त्रयति एषः कंप्यूटर इत्यस्य मुख्य मेमोरी इत्यस्य प्रयोगान् व्यवस्थापयति एषः फाइल सामग्रीन् व्यवस्थापने कार्यान्वयने च भवतः सहायं करोति ऑपरेटिंग सिस्टम इत्यस्य भागद्वयं वर्गीकर्तुं शक्यते कैरेक्टर यूजर इंटरफेस ग्राफिकल यूजर इंटरफेस एकैकशः वयं अस्मिन् संदर्भे विचारयामः कैरेक्टर यूजर इंटरफेस अस्मिन् कथञ्चित् आइकॉन चित्राणि वा नैव भवति एषः केवलं अक्षर लेखादि माध्यमेन चलति वयं CUI इत्यस्योपरि लेखकीय निर्देशः यथा रीनेम CLS CD MD तथा DIR डायरेक्टरी वा उपरि निर्देशेन कार्यकर्तुं शक्यते CUI इत्यस्य एकम् उदाहरणमस्ति डिस्क ऑपरेटिंग सिस्टम इति ग्राफिकल यूजर इंटरफेस इत्यस्य पृष्ठभूमिः चित्राधारितो भवति तथा च तेन सार्धं बहवः आइकॉन अपि भवन्ति GUI एतं पुनः भागद्वये विभाजितं कर्तुं शक्यते सम्पत्ति स्वामियुता सॉफ्टवेयर प्रणालीं स्वतंत्र किं वा निःशुल्क सॉफ्टवेयर साम्पत्तिकः एतादृशः कम्प्यूटर सॉफ्टवेयरः अस्ति यस्य अनुज्ञप्तिः कॉपीराइट धारकस्य विशिष्टन्याय कानूनी अधिकारस्य क्षेत्रे भवति मालिकाना सॉफ्टवेयर इत्यस्य उपयोगार्थम् अनुज्ञप्तेः आवश्यकता भवति यस्य मानदेयं दत्त्वा भुगतानं कृत्वा एव प्राप्तं भवति अस्य प्रयोगः वैधानुज्ञप्तेः अनन्तरम् एव कर्तुं शक्यते उपयोगकर्ता तत् न परिवर्तयितुं न प्रसारयितुं न एव पठितुं तथा च नैव पुनः वितरयितुं शक्यते एषः सः सॉफ्टवेयरः अस्ति यम् उपयोगकर्ता इंटरनेटतः मानदेयं विना डाउनलोड इति कर्तुं शक्यते एषः एकः स्वच्छन्द लाइसेंस स्रोत माध्यमेन उपलब्धो भवति यः उपयोगकर्तारं सॉफ्टवेयर इत्यस्य परिवर्तयितुं वितरयितुं पुनः वितरयितुं च स्वतंत्रता ददाति यद्यपि परिवर्तनार्थं कॉपीराइट इत्यस्य अधिकारः नैव दत्तवान् स्वतंत्र अथवा मुक्त सॉफ्टवेयर इत्यस्य सामान्य उदाहरणमस्ति यूनिक्स लिनक्स ओरो रायुएक्स ऑनन सोलरिस इति वयम् माइक्रोसॉफ्ट विंडोज इत्यस्य संदर्भे ज्ञातव्यम् यत् सर्वेषु अत्यधिक प्रचलितम् ऑपरेटिंग सिस्टम इति वर्तते अयि किमिदं सत्यम् मया सॉफ्टवेयर विंडोज विषये बहु श्रुतम् माइक्रोसॉफ्ट विंडोज माइक्रोसॉफ्ट द्वारा विकसितो अथवा विक्रीतो ग्राफिकल इंटरफेस ऑपरेटिंग सिस्टम इत्यस्य श्रृंखला वर्तते
बहुधा यस्य कम्प्यूटरस्य वयं प्रयोगः कुर्मः तस्मिन् माइक्रोसॉफ्ट विंडोज इत्यस्य ऑपरेटिंग सिस्टम पूर्वतः एव स्थापितो भवति। भवतः कम्प्यूटरे विंडा ऑपरेटिंग सिस्टम नास्ति, तर्हि भवान् अनुज्ञप्त प्राप्तः सॉफ्टवेयर प्रमाणितो सॉफ्टवेयरस्य विक्रेतातः क्रेतुं शक्यते, अथवा अयं सॉफ्टवेयरं माइक्रोसॉफ्ट इत्यस्य वेबसाइटतः अपि ऑनलाइन क्रीतुं शक्यते। GUI इंटरफेस प्रोग्राम इत्यस्य प्रयोगार्थम् अथवा तान् संग्रहार्थं भवतः सहायतां करोति। विंडोज WYSIWYG प्रकारस्य इंटरफेसः भवति, यस्य अर्थः भवति यत् यः भवतः पश्यति सः एव भवान् प्राप्नोति। यदि भवतः कंप्यूटरस्य ऑपरेटिंग सिस्टम विंडोज इति वर्तते, तर्हि कंप्यूटर प्रारंभ कुर्वन् एव प्रथमः दृश्य स्क्रीन इति डेस्कटॉप इति कथ्यते। भवान् विंडोज डेस्कटॉपस्य प्रयोगः सर्वः प्रोग्राम संचालिते अथवा संगठिते कर्तुं शक्यते। डेस्कटॉप द्वौ भागयोः विभाजितौ स्तः, मुख्य भागः अथवा विंडोज डेस्कटॉप तथा च टास्क बार इति च। अधः सूक्ष्मां पट्टिकां टास्क बार इति कथ्यते। टास्क बारे स्टार्ट बटन भवति, यस्य माध्यमेन वयं कंप्यूटरस्य अन्य प्रोग्रामिषु गच्छामः। टास्क बारस्य पृष्ठभूमिं वॉलपेपर इति कथ्यते। कंप्यूटरं प्रारभ्यते यत् प्रथमः दृश्यः दृश्यते तत् डेस्कटॉप इति कथ्यते। डेस्कटॉप उपरि दृश्यमान लघु लघु चित्रम आइकॉन इति कथ्यते। एषः आइकॉन फाइल प्रोग्राम तथा फोल्डरस्य शॉर्टकट लघु मार्गः भवति, येन माध्यमेन अस्मिन् अन्य परिश्रमं विना शीघ्रं गन्तुं शक्यते। बहवः कार्यक्रमाः अथ च टास्क बार इत्यत्र सर्वेषां संकेतानां कृते प्रदत्त स्थानं यदि अल्पं स्यात्, तर्हि एकस्य समूहस्य चिह्नानि एकस्मिन्नेव समूहे आयान्ति। एप्लिकेशन अथवा प्रोग्राम अस्यैव आइकॉन माध्यमेन एक्सेस उपयोगः कर्तुं शक्यते। बहवः एप्लिकेशन अथवा प्रोग्राम चलन्तः सन्ति तथा च टास्क बार उपरि सर्वे आइकॉनार्थं स्थानं न्यूनं भवेत्, तर्हि समानः आइकॉन एकस्मिन् समूहे आगच्छन्ति। स्टार्ट बटन माध्यमेन भवान् अन्यः प्रोग्राम अथवा सिस्टमस्य अन्याः उपयोगितायाः प्रयोगं कर्तुं शक्यन्ते। स्टार्ट मेनू अस्मिन् प्राप्ते कंट्रोल पैनलस्य उपयोगः कंप्यूटरे विभिन्नः हार्डवेयर तथा सॉफ्टवेयरस्य च विन्यासे अथवा सेटिंग इत्यस्य परिवर्तनार्थं प्रयोगं भवति। स्टार्ट मेनू इत्यस्य हेल्प सहायकः सपोर्ट समर्थकश्च मेनू इत्यस्य उपयोगः विंडोज उपरि कार्यस्य संदर्भे आवश्यकतायाः सहायतां प्राप्तुं क्रियते। स्टार्ट मेनू इत्यस्य सहायतायाः भवान् मात्र एकस्मिन् क्लिकतः कंप्यूटरं निर्वाप्तुं शक्यते, लॉग ऑफ अथवा पुनः चालयितुं शक्यते। निम्नलिखितायाः प्रक्रियातः भवान् स्वसिस्टमस्य दिनांकः अथवा समयश्च परिवर्तयितुं शक्यते। प्रथमः टास्क बार उपरि दक्षिणदिशि दृश्यमान दिनांक अथवा समयस्योपरि क्लिक कुरु। तदा एका घटिका अथवा दिनांकपट्टिका कैलेंडर प्रकटयिष्यति। तदा समयं अथवा दिनांकं परिवर्तन लिंक उपरि क्लिक कुरु। तदनन्तरं समयं अथवा दिनांक परिवर्तनस्य बटन उपरि क्लिक कुरु। समय दिनांकं च निर्धारयतु। तदा तत्र नुदतु। परिवर्तनं सुनिश्चेतुं ह इत्यत्र नुदतु। समय दिनांक वाक्य प्रणाली कोष्ठं पिहितम्। डेस्कटॉप इति दृश्यमान स्क्रीन इत्यस्य तद्भागमस्ति यस्य भवान् कंप्यूटर प्रारंभम लॉग ऑन कृत्वा एव दृश्यते। आइकॉन इत्यस्य पृष्ठे दृश्यमान चित्राणि दृश्यानि वा वॉलपेपर अथवा डेस्कटॉप इत्यस्य पृष्ठभूमिः कथ्यते।
यदा भवान् स्वकम्प्यूटरं किञ्चित् कालं निष्क्रियरूपेण त्यजति तदा यत् चित्रस्य अथवा लेखादयस्य चलचित्राणि तत्र प्रदर्शयति तत् स्क्रीन् सेवर् इति कथ्यते। भवान् स्वकम्प्यूटरस्य वाल्पेपर् अथवा डेस्कटॉप इत्यस्य पृष्ठभूमिः आइकॉन स्वेच्छानुसारं चित्रं दृश्यं वा परिवर्तयितुं शक्यते। प्रथमः डेस्कटॉप इत्यस्य रिक्तस्थाने माउस इत्यस्य दक्षिण बटन नुदतु। तदनन्तरं सूच्याः वैयक्तिक विकल्पस्य उपरि क्लिक कुरु। डेस्कटॉप इत्यस्य पृष्ठभूमिः उपरि क्लिक कुरु। तदनन्तरं चित्रं चिनुत तथा च तं डेस्कटॉपस्य पृष्ठभूम्यां स्थापयतु। अन्ते सेव अथवा सुरक्षित बटन नोदयित्वा परिवर्तितस्य सुरक्षितं कुरु। यदि भवान् डेस्कटॉपस्य स्क्रीन् सेवर इत्यस्य परिवर्तयितुम् इच्छति तर्हि अधोलिखिता प्रक्रिया स्वीकरोतु। प्रथमः डेस्कटॉपस्य रिक्तस्थाने माउस इत्यस्य दक्षिण बटन नुदतु। तदनन्तरं सूच्याः वैयक्तिक विकल्पस्य उपरि नुदतु। डेस्कटॉप इत्यस्य स्क्रीन् सेवर लिंक उपरि नुदतु। तदा स्क्रीन् सेवर इत्यस्य ड्रॉप डाउन मेन्यू उपरि नोदयित्वा सूचितः स्क्रीन् सेवर चिनोतु। तदनन्तरं स्क्रीन् सेवर चालयितुं वेट कॉम्बो बॉक्सतः प्रतीक्षा समयस्य निमिषं निर्धारयतु। तदनन्तरं स्क्रीन् सेवर इत्यस्य प्रीव्यू बटन इति नुदतु। साम्प्रतं स्क्रीन् सेवर इत्यस्य अप्लाई बटन इति नुदतु। अन्ते च सेव अथवा सुरक्षित बटन नोदित्वा परिवर्तनं सुरक्षितं करोतु। अधुना रोहन एतद् स्मरतु यत् एकस्मिन् कम्प्यूटरे ऑपरेटिंग सिस्टम तथा व्यक्तिगत कार्यक्रमाणां कृते उपलब्धः कथञ्च सूचनां फाइल इति कथ्यते। एकः फाइल एकं पत्रं चित्रं संगीतं अथवा चलचित्रं अपि भवितुम् अर्हति। बहवः फाइल आदीन एकस्मिन् स्थाने व्यवस्थापयितुं भवान् एकः फोल्डर इत्यस्य निर्माणं करोति। भवान् कम्प्यूटर यन्त्रस्य कथञ्चित् ड्राइव इत्यस्मिन् फाइल अथवा फोल्डर इत्यस्य निर्मातुं शक्यते। फाइल अथवा फोल्डर निर्माणानन्तरं भवान् तस्य नाम अपि परिवर्तनं कर्तुं शक्यते। तस्य प्रतिलिपिः अपि निर्मातुं शक्यते। ताम् कुत्रापि स्थापयितुं शक्यते तथा च ताम् आवश्यकतानुसारं उन्मार्जनम् अपि कर्तुं शक्यते। वयं ड्राइव इत्येषु नूतन विवरणं कथं निर्मातुं शक्नुमः? सुकरः अस्ति। भवान् निम्न प्रक्रिया स्वीकरोतु। प्रथमः स्टार्ट बटन इत्ययं नोदयित्वा स्टार्ट मेन्यू इति उद्घाटयतु। तदा कम्प्यूटर विंडो अथवा विंडोज एक्सप्लोरर प्रदर्शयितुं कम्प्यूटर इत्योपरि नुदतु। तदा डी ड्राइव इत्यस्मिन् उपलब्धान् सामग्रीन् द्रष्टुं डी ड्राइव इत्यस्योपरि नुदतु। नवीनः फोल्डर निर्माणाय मीनू बार इत्यस्मिन् नवीन फोल्डर उपरि नुदतु। नवीनः फोल्डरस्य नाम दातुं शक्यते तस्मिन् इंटर नुदतु। भवान् फोल्डरस्य अन्तः अपि फोल्डर निर्मातुं शक्यते यम् सब फोल्डर इति कथ्यते। एकस्य फोल्डरस्य चयनं करोतु तथा तम् उद्घाटयतु। तस्मिन् रिक्तस्थाने राइट क्लिक कुरु। तदा पॉप अप मेन्यू प्रकटयिष्यति। तस्मिन् सर्वप्रथमः नवीनः उपरि नुदतु तथा च पुनः फोल्डर चिनोतु। एकः फोल्डर निर्माणं भविष्यति। फाइल अथवा फोल्डर इत्ययम् उद्घाटनाय निम्नलिखितस्य अनुसरणं कुरु। प्रथमः स्टार्ट बटन इत्ययं नोदयित्वा स्टार्ट मेन्यू उद्घाटयतु। तदा कम्प्यूटर विंडो अथवा विंडोज एक्सप्लोरर प्रदर्शयितुं कम्प्यूटर इत्योपरि नुदतु। तदा डी ड्राइव इत्यस्मिन् उपलब्धान् सामग्रीन् द्रष्टुं डी ड्राइव इत्यस्योपरि नुदतु।
तदा यस्य फोल्डरं भवान् उद्घाटयितुम् इच्छति तस्मिन् उपरि डबल क्लिक कुरु। तं फोल्डरस्य अन्तः यस्य सब फोल्डर अथवा फाइल इत्यस्य भवान् उद्घाटयितुम् इच्छति तस्योपरि डबल क्लिक कुरु। यदा भवान् डी ड्राइव इत्यस्मिन् फोल्डर सब फोल्डर फाइल निर्माति तर्हि स्वचालित रूपेण न्यू फोल्डर न्यू टेक्स्ट डॉक्यूमेंट इत्यस्य नामतः संरक्षितो भवति। फोल्डर अथवा सब फोल्डर अथवा फाइल इत्यस्य नाम परिवर्तनार्थं तस्योपरि राइट क्लिक कुरु। नवीनः पॉप अप इत्यस्मिन् नाम परिवर्तनम् इति चिनोतु। नवीनं नाम लिखतु तथा च इंटर नुदतु। फोल्डर अथवा सब फोल्डर अथवा फाइल इत्यस्य नाम परिवर्तनं भविष्यति। विंडोज ऑपरेटिंग सिस्टम इत्यस्मिन् ईषत् सहायक सामग्री भवति या अत्यंत उपयोगी भवति। वयं किञ्चित् उपयोगी सामग्रीषु विषये जानीमः। तान उपयोगी सामग्रीन् द्रष्टुं निम्न दिशा निर्देशस्य अनुकरोतु। प्रथमः स्टार्ट बटन नोदयित्वा स्टार्ट मेनू उद्घाटय। अनन्तरं माउस इत्यनेन ऑल प्रोग्राम उपरि चिह्नं कुरु। तदनन्तरं एक्सेसरीज उपरि नुदतु। अत्र विभिन्नाः एक्सेसरीज इत्यस्य सूचयः भवन्ति। संबंधितः एक्सेसरीज उपरि नुदतु। पेंट इत्यस्य प्रयोगः चित्र निर्माणे तत्परिवर्तने दर्शने इत्यादि कार्येषु भवति। भवान् वर्णस्य प्रयोगं कृत्वा रक्तवर्णक्षेत्रे चित्रकलां कृत्वा साम्प्रतिके चित्रे चित्रकलां कर्तुं शक्यते। भवान् तस्य चित्रस्य प्रतिलिपिं स्वीकृत्य अन्य प्रलेखेषु संश्लेषणम् अथवा पेस्ट कर्तुं शक्यते। वयं वर्णस्य प्रयोगं कथं कर्तुं शक्नुमः? पेंट इत्यस्य उपयोगार्थं सर्वप्रथमः स्टार्ट बटन इत्यस्य नोदयित्वा स्टार्ट मेनू इति उद्घाटय। तदनन्तरं माउस इत्यनेन ऑल प्रोग्राम उपरि चिह्नं करोतु। एक्सेसरीज उपरि नोदयित्वा पेंट इति चिनोतु। तदा पेंट विंड इति दृश्यते। भवान् द्रक्ष्यति यत् पेंट विंडो चतुर्षु भागेषु विभक्तः अस्ति। पेंट बटन इति, क्विक एक्सेस टूल बार इति, ड्राइंग एरिया इति, रिबन इति च। पेंट बटन इत्यनेन सार्धं भवान् अनेकानि कार्याणि कर्तुं शक्यते। पेंट बटन इत्यस्य विभिन्नः विकल्पः उद्घाटम ओपन नवीनः न्यू संरक्षितं कुरु सेव तथा मुद्रणं प्रिंट इति। क्विक एक्सेस टूलबार इत्यस्य बहुधा प्रयोगीनीय उपकरणस्य यथा सुरक्षितं सेव रीडू अनडू इत्यादयः शीघ्रतया उपलब्धार्थं भवतः सहायतां करोति। रिबल इत्यत्र द्वे टैब प्रणाली के स्तः होम व्यू च। होम टैब तान उपकरणान उपलब्धं कारयति यत् चित्र निर्माणे अथवा तत् संशोधने प्रयुक्तो भवति। एतानि क्लिपबोर्ड ब्रष्ठा टूल शॉप और कलर इत्यादयः भवन्ति। क्लिपबोर्ड इत्यस्मिन् विकल्पत्रयं भवति कट कॉपी पेस्ट इति च। यस्य विकल्पस्य प्रयोगं कृत्वा भवान् पेंट उपरि चिह्नित वस्तून कर्तनं प्रतिलिपि प्रतिबिंब निर्माणं अथवा संश्लेषणं अपि कर्तुं शक्यते। विकल्पोऽयं एकस्य विषयस्य बहुधा प्रयोगाय भवतः सहायतां करोति। प्रतिबिंब चयनं भवन्तं तान् विषयान् चयने संपादिते च सहायतां करोति। यान् भवान् चिनुतम् इच्छति कर्तनशिल्पनम् इच्छति आकृत्यां परिवर्तनम् इच्छति अथवा भ्रामयितुम् इच्छति। उपकरणस्य चयनं भवन्तं विभिन्नानि उपकरणानि उपलब्धं कारयति येन भवान् आकृतिं निर्माणं अथवा संपादनं कर्तुं शक्यते। एतानि उपकरणानि सन्ति लेखिनी पेंसिल रंजनम रंगना लेखनम लिखना उन्मार्जनम मिटाना रंगोत्थापनम तथा च विशालकरणम इति।
ब्रश इत्यस्मिन् उद्घाटने अधोगच्छन् एकः मेनु इति भवति येन भवान् चित्र निर्माणार्थं विभिन्नानि प्रकरणानि ब्रश इत्यस्य चिनुतम् इच्छन्ति आकृति विकल्पेन भवान् स्वचित्राणि विभिन्न आकृतिः प्रदातुं शक्यते रंग विकल्पेन भवान् स्वचित्राणि विभिन्न रंजनं कर्तुं शक्यते अग्रजे भवती उक्तवती यत् माइक्रोसॉफ्ट विंडो विपरीतं निःशुल्कं ऑपरेटिंग सिस्टम अपि समुपलब्धो वर्तते तस्मिन् विषये किमपि अधिकं वदतु आम रोहन लाइनेक्स इत्येकः बहु प्रसिद्धः निःशुल्कस्य श्रोतस्य ऑपरेटिंग सिस्टम अस्ति इदं सॉफ्टवेयर सर्वेभ्यः निःशुल्क अस्ति तथा च इंटरनेट इतः डाउनलोड अपि कर्तुं शक्यते चल वयम् इत्यस्मिन् विषये दृष्टिपातं कुर्मः लिनक्स यूनिक्स ऑपरेटिंग सिस्टम इत्येकः बहु प्रसिद्धो प्रकारः अस्ति यः लिनक्स टोर वाल्डस इत्यनेन विकसितः अस्ति लिनक्स माइक्रोसॉफ्ट विंडो इति अन्यः ऑपरेटिंग सिस्टम इति वत् भवति लिनक्स इत्यस्य एका विशेषता वर्तते यत् अयम् अत्यंत गतिशीलः वर्तते उपयोगकर्ता अस्य विकसितार्थं संशोधनार्थं अथवा प्रसारितार्थं स्वतंत्रः वर्तते लिनक्स इत्यस्य प्रकारद्वयेन प्राप्तुं शक्यते निशुल्क डाउनलोड अथवा वितरणस्य उपयोगं कृत्वा लिनक्स इति विश्वे कोट्यः उपयोगकर्तृभिः सफलतापूर्वकं उपयोगं कुर्वन्तः सन्ति लिनक्स इत्यस्य सर्वान् आवश्यक भागान् इंटरनेटतः निशुल्क डाउनलोड इति कर्तुं शक्यते वितरणस्य लिनक्स उपयोगार्थं एकः वैकल्पिकः मार्गः वर्तते यत् विभिन्न कंपनी द्वारा प्रस्तुतोस्ति यस्मिन् विविध प्रकारस्य एप्लिकेशन अथवा इंस्टॉल करणीय प्रोग्रामतः युक्तम् अस्ति यत् लिनक्स इत्यस्य अधिष्ठापनस्य सुलभं करोति एकः बहु प्रसिद्धः लिनक्स इत्यस्य वितरणकर्ता भवति यत् अबंटू इति कथ्यते यः कॉनिकल कंपनी इत्यनेन वितरितं क्रियते अधुना अस्मान् अबंटू इत्यस्य सन्दर्भे ज्ञातव्यम् अबंटू एकः स्वतंत्रः निःशुल्कः सॉफ्टवेयर इत्यस्य प्लेटफॉर्म अस्ति यः स्मार्टफोन टैबलेट तथा कंप्यूटर माध्यमेन सर्वत्र चालयति अबंटू अस्मिन् एकः ग्राफिकल यूजर इंटरफेस अथवा यूजीआई इति भवति यः अस्य विंडो अथवा एंड्रॉइड यथा अन्यः प्रचलितः ऑपरेटिंग इतिवत् भवति अबंटू इत्यस्य वर्जन 12.10 डिफॉल्ट डेस्कटॉप वातावरण प्रारूपे यूनिटी उपयोगः करोति यूनिटी इति डेस्कटॉप तथा पृष्ठभूमि द्विधा स्थापयति यत् मेनूबार तथा लॉचर इति कथ्यते मेनूबार डेस्कटॉप इत्यस्य शीर्षे अवस्थितो क्षैतिज पट्टिका इति अस्ति लॉचर एकः सरला पट्टिका वर्तते मेनूबार अस्मिन् सामान्यं कार्यं सम्मिलितमस्ति यः अबंटू 12.10 अस्मिन् उपयोगः भवति यः आइकन्स मेनूबार इत्यस्य दक्षिणतः भवति तं संकेतक्षेत्रम् इति कथ्यते कीबोर्ड सूचकः भवतः कीबोर्ड लेआउट इति चेतुं तथा च कीबोर्ड इत्यस्य प्राथमिकतायाः परिवर्तनस्य अनुमतिं ददाति संदेश सूचके सर्वेभ्यः सोशल एप्लिकेशन इति सम्मिलितं क्रियते यः तत्काल इंस्टेंट मैसेजर क्लाइंट ईमेल क्लाइंट माइक्रो ब्लॉगिंग एप्लिकेशन तथा अन्यः सामान्यः एप्लिकेशन इत्यादीन सम्मिलितं करोति नेटवर्क सूचकः भवन्तं तारयुक्तः अथवा तारमुक्तः नेटवर्क सौकर्येण योजयति तथा नेटवर्क कनेक्शन प्रबन्धितार्थं अनुमतिं प्रददाति ध्वनि सूचकः ध्वनिमात्रा माध्यमेन सुष्ठु प्रकारेण उपयोगः स्वस्मिन् म्यूजिक प्लेयर तथा ध्वनि सेटिंग्स इत्यस्य समायोजितार्थं एकः सुकरा रीतिः प्रददाति
घटिका उचित समयः प्रदर्शयति तथा कैलेंडर अपि समयः अथवा तिथिः सेटिंग सस्य उपयोगार्थं सुकरा रीतिः समुपलभ्यते। यूजर मेन्यू भवन्तं पृथक् पृथक् उपयोगकर्तारः तथा ऑनलाइन सामग्रीं तथा उपयोगकर्तारः गणना पञ्जिका मध्ये परिवर्तनस्य अनुमतिं ददाति। एकः सत्रः अथवा सेशन सूचकः सिस्टम सेटिंग्स इत्यस्य उपयोगार्थं सॉफ्टवेयर अपडेट कर्तुं प्रिंटर डिवाइस लॉक कर्तुं सेशन विकल्पं प्रदानाय कंप्यूटर पुनः आरंभाय अथवा संपूर्ण रीत्या पिधानाय सुकरः मार्गः समुपलभ्यते। एप्लिकेशन मेनू एकः प्रणाली वर्तते यतः कस्यापि एप्लिकेशन विभिन्न कार्याणि यथा परिवर्तनाय दर्शनाय इत्यादयः निष्पादनं कर्तुं शक्यते। अन्यः GUI वातावरणस्य विपरीतः यूटिलिटी इत्यस्मिन् आवेदन मेनू मेनू बार इत्यस्य वामतः स्थितः अस्ति। एकस्य विशिष्टस्य आवेदनस्य द्रष्टुं भवान् सूचकस्य प्रयोगं कृत्वा डेस्कटॉप इत्यस्य मेनूबार उपरि आवेदनस्य आइकन इत्यर्थं माउस स्थानांतरितं कर्तुं शक्यते। अयं डेस्कटॉप इत्यस्य मेनूबार इत्यस्मिन् स्वस्य उपरि स्थापयित्वा एप्लिकेशन सक्षमः करिष्यति, अत एव तं एप्लिकेशन दर्शनं तथा प्रयोगः कर्तुं शक्यते। माउस मेनूबार इतः दूरं गच्छति, सः फीचर यः एप्लिकेशन पश्यति। एप्लिकेशन इत्यस्य मेनू केवलं यदा आवश्यकता भवति यदा ते नेटबुक तथा लैपटॉप उपयोगकर्तारः सौकर्यं भवति तथा च अस्य अधिक निशुल्कस्य कार्यं स्थानं प्रददाति। ऊर्ध्वार्धः पट्टिकायाः आइकन्स यः स्क्रीन इत्यस्य वामतः भवति लांचर इति कथ्यते। यदा अयं लांचर चालयति तर्हि एषः सक्रियः आइकन्स इत्यस्य एप्लिकेशन सुलभ मार्गः प्रददाति। लांचर इत्यस्मिन् शीर्षे उपरि प्रथमः आइकन डैश इति कथ्यते, यः एकः निर्णायकः अन्वेषणम् अथवा मूलतत्त्वम् अस्ति। डैश एकं यंत्रमस्ति येन भवान कंप्यूटर उपरि एप्लिकेशन अथवा फाइल इत्यस्य शीघ्रतया अन्वेष्टुं शक्यते अथवा तत्र गन्तुं शक्यते इति। डैश इत्यस्य अन्वेषणार्थं लांचर इत्यस्य शीर्षे उपरितः आइकन यत्र अबंटू इत्यस्य प्रतीकः चिह्नं च अस्ति तत्र नुदतु। एकस्य एप्लिकेशन इत्यस्य योजनार्थं लांचर इत्यस्य एप्लिकेशन आइकन उपरि दक्षिणतः नुदतु तथा च पुनः लांचर इत्यस्य लॉक इति चित्वा एप्लिकेशन इत्यस्य रन इति करोतु। लांचरतः एकः एप्लिकेशन लोपनार्थं प्रथमः एप्लिकेशन आइकन उपरि दक्षिणतः नुदतु, पुनः अनलॉकतः लांचर इत्यस्य चयनं करोतु। डैश इति प्रणाली अस्ति। एतया सहायतया भवान् सङ्गणके एप्लिकेशन विवरणानां द्रुततया अन्वेषणं कर्तुं पारयामः। डैश इत्यमुम् अन्वेष्टुं लॉन्चर इत्यस्य सर्वोपरि आइकन स्थले अबंटू इत्यस्य प्रतीकोपरि नुदतु। डैश आइकन चयनं कुर्वन् एव एकः अन्यः विंडोज आगच्छति यस्मिन् शीर्षोपरि सर्च बार सार्धं सम्प्रति प्रयुक्ताः एप्लिकेशन फाइल तथा डाउनलोड इत्यादयोपि संग्रहः भविष्यति। डैश इति भवन्तं स्थानीय स्तरस्य अथवा पूर्व सूचनायाः अन्वेषणस्य अनुमतिं ददाति। डैश इत्यस्य मुख्य रूपेण विशेषता द्वयमस्ति, फाइल अथवा फोल्डर अन्वेषणं तथा एप्लिकेशन अन्वेषणं इति च। वर्कस्पेस भवन्तं एप्लिकेशन इत्यस्य एकस्मिन् समूहे व्यवस्थापनाय अनुमतिम् अस्ति, यः अव्यवस्थानं न्यूनं करोति तथा डेस्कटॉप नेविगेशन सुवर्धनं करोति। मूलरूपेण अबंटू इत्यस्मिन् चत्वारि वर्कस्पेस इति भवन्ति। एक वर्कस्पेसतः अन्यः वर्कस्पेस उपरि गमनाय लांचर उपरि वर्कस्पेस स्विचर उपरि नुदतु। I am application bhavantam
एक वर्क स्पेस तः अन्य वर्क स्पेस उपरि गमनस्य अनुमतिं ददाति। न्यूनतम पिञ्जः विंडोज वर्तमान समये पृष्ठपटलात् अपाकृत्य तं लॉन्चर स्थले स्थापयति। अधिकांशः पिञ्जः एप्लिकेशन पृष्ठं विंडो इत्यमुं संपूर्ण पटले प्रसारयति। विंडोज प्रणालीं पिधातुं विंडोज इत्यस्य उपरि कोणे प्रदत्त क्रॉस पिञ्जे नुदतु। विंडोज पिहिताय विंडोज इत्यस्य उपरि वामतः कोणे प्रदत्तः क्रॉस बटन उपरि नुदतु। विंडो इत्ययं वर्कस्पेस उपरि इतस्ततः नेतुम् अथवा उन्मार्जितुम् माउस इत्यस्य पॉइंटर विंडो इत्यस्य टाइटल बार उपरि नयतु तथा माउस इत्यस्य वामतः बटन माध्यमेन नुदतु तथा वामतः बटन नोदयित्वा विंडो इत्यस्य आकर्षय। विंडो इत्यस्य आकार परिवर्तनार्थं माउस पॉइंटर विंडो इत्यस्य शीर्षोपरि अथवा कोणे एवं प्रकारेण स्थापय यत् माउस पॉइंटर द्वितः तीर एव परिवर्तयेत्। यम् रिसाइज आइकन इति कथ्यते। माउस इत्यस्य वामतः बटन माध्यमेन नोदतु तथा वामतः बटन नोदयित्वा विंडो इत्यस्य आकर्षय। कंप्यूटर इति फाइल इत्यस्य अन्वेष्टुं प्रकार द्वयमस्ति। साक्षात् लॉन्चरस्य डैश माध्यमेन यत्र विवरणं सुरक्षितमस्ति तं अन्वेष्टुं तत्र गन्तव्यम्। सामान्यतया प्रयोगे उपयुज्यमानेषु फोल्डर विवरणेषु अधुनावधौ प्रयुक्त विवरणेषु फाइल किंवा फोल्डर टूल इत्यस्य प्रयोगं कुरु। गो मेनू सामान्यतः उपयोगार्थं फोल्डर इत्यस्य सूची भवति। गो इति गन्तुम् स्वस्य माउस इति बार उपरि शीर्षे आनय तथा गो इति चिनुत। तदा मेनू इत्यस्मिन् कंप्यूटर उपरि नोदयित्वा स्व कंप्यूटर इति फाइल अन्वेषय। यदि भवान् होम नेटवर्क स्थापयति तर्हि भवन्तं सहभागितः फाइल अथवा फोल्डर इत्यर्थं मेनू इत्यस्मिन् प्रकाराः प्राप्स्यति। होम फोल्डर इत्यस्य प्रयोगः व्यक्तिगत फाइल इति संग्रहार्थं क्रियते। अयम् उपयोगकर्तारः लॉगिन नामवत् भवति। अस्मिन् बहवः फोल्डर एव अस्ति यत् इंस्टॉलेशन समये स्वयमेव निर्माति। अस्मिन् डेस्कटॉप अभिलेखः डाउनलोड म्यूजिक संगीतम चित्रम पब्लिक पैम्पलेट्स तथा चलचित्रम सम्मिलितः अस्ति। यथा विंडो इत्यस्य पार्श्वे फाइल अथवा फोल्डर इत्यन्वेष्टुं विंडो एक्सप्लोरर भवति तथैव अबंटु इत्यस्य फाइल अथवा फोल्डर अन्वेषणाय डिफॉल्ट रूपेण नॉटिलस फाइल मैनेजर इत्यस्य प्रयोगः करोति। अग्रजे नॉटिलस फाइल मैनेजर किं भवति? सुलभः। डेस्कटॉप उपरि एकः फोल्डर उपरि च डबल क्लिक कुरु। नॉटिलस फाइल मैनेजर विंडो स्वयमेव आगच्छति। डिफॉल्ट विंडो इत्यस्मिन् निम्न विशेषताः वर्तन्ते। मेनू बार टाइटल बार टूल बार वाम पैन तथा दक्षिण पैन इति। नॉटिलस नेविगेट कर्तुं निम्न पदानि वर्तन्ते। फोल्डर मध्ये नेविगेट कर्तुं नॉटिलस फाइल मैनेजर इत्यस्य वामतः पैन इत्यस्मिन् पुस्तके चिह्नस्य प्रयोगं कुर्वन्तु। प्रत्यागतार्थं पाथ बार इत्यस्मिन् फोल्डर इत्यस्य नाम उपरि नुदतु। एक इव दृश्यमान फोल्डर उपरि डबल क्लिक इति भवन्तं तत् नेविगेट कर्तुं सहायतां करिष्यति। नॉटिलस इत्यनेन सार्थं फाइल इत्यस्य उद्घाटनार्थं तत् आइकन उपरि डबल क्लिक कुरु अथवा आइकन उपरि दक्षिण क्लिक कुरु तथा ओपन विद विकल्पेषु एक एव चिनुत। नॉटिलस इत्यस्मिन् एकः नवीनः फोल्डर निर्माण अथवा सेव कर्तुं प्रथमः फाइल उपरि क्लिक कुरु अनन्तरं क्रिएट न्यू फोल्डर इति उपरि नुदतु। तदनन्तरं निर्मितान् डिफॉल्ट फोल्डर इत्यस्य नाम
अनटाइटल्ड फोल्डर इत्यस्य इच्छानुसारं नवीनं नाम ददातु। अयं नॉटिलस इत्यस्मिन् सुरक्षितः भविष्यति। फाइल अथवा फोल्डर इत्यस्य प्रतिलिपिः निर्माणस्य स्टेप्स सन्ति। प्रथमः एडिट उपरि नुदतु, पुनः आइटम उपरि नुदतु अथवा राइट क्लिक कुरु तथा पॉप अप मेनू तः कॉपी इति चिनुत। अधुना भवतः कॉपी इति कृतः। फाइल इत्यस्य वांछित स्थाने पेस्ट इति च कुरु। भवान् निम्न प्रकारेण अनेकाः नॉटिलस विंडो अपि उद्घाटयितुं शक्यते। प्रथमः फाइल इति निर्मय, अनन्तरं न्यू विंडो इत्योपरि नुदतु। एषः नवीनः विंडो उद्घाटयति तथा भवन्तं फाइल अथवा फोल्डर इत्यस्य स्थानद्वयेन ड्रैग इति करणस्य अनुमतिं ददाति। नवीनः टैब उद्घाटयितुं प्रथमः फाइल इत्योपरि नुदतु, पुनः न्यू टैब इति। फाइल इत्यस्य ब्राउजिंग इत्यर्थं प्रयोग करणीयः स्थानस्य उपरि द्वौ टैब युक्तः एकः नवीना पंक्तिः आगमिष्यति। द्वितीयः पेन इति उद्घाटयितुं व्यू उपरि नुदतु, पुनः एक्स्ट्रा पेन उपरि च। एषः भवन्तं टैब अथवा विंडो इत्यस्य माध्यमेन स्विच कर्तुं विनैव स्थानद्वये एकेन सह द्रष्टुं सुविधा प्रददाति। भवान् नॉटिलस अथवा डैश इत्यनेन प्रयोगेन फाइल अथवा फोल्डर इति अन्वेष्टुं शक्यते। प्रथमः नॉटिलस इत्यस्मिन् गो सर्च फॉर फाइल उपरि नुदतु अथवा कंट्रोल सार्धं एफ नुदतु। पुनः रुच्यानुसारं यदन्वेष्टुम् इच्छति तत् लिखतु। डैश इत्यस्मिन् शीर्षोपरि सर्च बार भवान् केवलं अन्वेषणस्य टर्म लिखतु। अबंटू इत्यस्मिन् लिब्रे ऑफिस सर्वेभ्यो प्रसिद्धः लोकप्रियश्च साइट इति अस्ति, यत् डिफॉल्ट रूपेण स्थापितः भवति। एषापि तथैव कार्यप्रणाली उपलब्धं कारयति यथा माइक्रोसॉफ्ट वर्ड, एक्सेल, पावरपॉइंट इत्यस्य। एषः निःशुल्कः स्वतन्त्रश्च सॉफ्टवेयर अस्ति। एतेषु सर्वेषु एप्लिकेशन यावत् लांचर माध्यमेन गन्तुं शक्यते। अस्मिन् निम्न घटक सम्मिलितः अस्ति, यः अन्यः ऑपरेटिंग सिस्टम इत्यस्मिन् पृथक् पृथक् नामना प्राप्यते। राइटर वर्ड प्रोसेसर, कैल्क स्प्रेडशीट, इम्प्रेस प्रेजेंटेशन मैनेजर, ड्रॉ ड्रॉइंग प्रोग्राम, बेस डेटाबेस, मैथ इक्वेशन एडिटर। किम् निशुल्कः स्वतन्त्रश्च सॉफ्टवेयर इत्यस्य विषये शिक्षा रुचिरा नास्ति चल। अधुना वयं रुचिरा गतिविध्यां भागः गृहीष्यामि। अग्रजे किम् चल दूरभाषयन्त्रं टैबलेट इति यन्त्रं अपि संगणक यन्त्रं इव ऑपरेटिंग सिस्टम संधारयन्ति। आम रोहन, संप्रति मोबाइल फोन अथवा टैबलेट अपि पर्सनल कंप्यूटर इव ऑपरेटिंग सिस्टम इत्यस्य विशेषता धारयति। सार्धं अन्य विशेषता अपि यथा टच स्क्रीन, सेल्युलर, ब्लूटूथ, वाईफाई, जीपीएस मोबाइल, नेविगेशन, कैमरा, वीडियो कैमरा, स्पीच रिकॉग्निशन, आवाज रिकॉर्डर, म्यूजिक प्लेयर इत्यादयश्च। अधिकांशे मोबाइल फोन इत्यस्मिन् एंड्रॉइड विंडोज अथवा सिम्बियन ऑपरेटिंग सिस्टम इति च भवति। ओह, अहम् चल दूरभाष यन्त्राणां विषये बहु ज्ञातुम् इच्छामि। किं भवती माम् अधिगन्तुं शक्नोति? आम् पूर्णतया। चल इतः आरम्भं करोमि यत् एकस्मिन् मोबाइल फोने विभिन्न सुविधायाः प्रयोगं केन प्रकारेण भवति। सर्वप्रथमः जानीमः यत् मोबाइल फोनतः कॉल केन प्रकारेण भवति। कॉल इत्यस्य कर्तुं प्रथमः कीपैड उपरि फोन संख्या लिखतु। यदि भवतः पार्श्वे स्मार्टफोन अस्ति तर्हि होम स्क्रीन उपरि फोन आइकॉन उपरि तदोपरि
टैप ददातु। भवान स्क्रीन उपरि संख्या पैड इति पश्यति, यस्मिन् संख्यातः भवान वार्तालापं कर्तुमिच्छति, तत् संख्यां लिखतु। तदनन्तरं वामतः हरित बटन अथवा उत्तर बटन इति नुदतु। स्मार्टफोन सति हरित बटन उपरि नुदतु। स्क्रीन दर्शयति यत् संख्या डायल इति भवति, कनेक्ट इति भवन अस्ति च। अनेन रीत्या भवान कॉल इति कर्तुं शक्यते। कॉल समाप्त्यर्थं रक्त बटन इति नुदतु अथवा रक्त बटन उपरि टैप ददातु। अधुना वयं शिक्षामहे यत् कॉल इत्यस्य उत्तरं केन प्रकारेण ददाति अथवा निरस्तः केन प्रकारेण भवति। कॉल कर्तुं वामतः हरित बटन अथवा उत्तर बटन नुदतु। स्मार्टफोन सति वामतः दक्षिणे स्वाइप इति करोतु। कॉल समाप्त्यर्थं रक्तवर्णात्मकं पिञ्जं नुदतु अथवा रक्तवर्णपिञ्जे टैप इति ददतु। स्मार्टफोन भवेत् चेत् वामहस्तात् दक्षिणहस्तं प्रति गच्छतु। वयं विगत संपृक्त संख्याम् उपरि कथं कॉल कर्तुं शक्नुमः? सुकरः अस्ति। प्रथमः होम स्क्रीन उपरि वामतः हरित बटन इति नुदतु। तत्र सर्वे डायल कृतः। स्मार्टफोन यदि भवेत् चेत् फोन यंत्रे आइकन स्थले टैप इति नुदतु। सर्वे नुदिताः प्राप्त संख्यायाः सूचीं प्रदर्शयिष्यति। तदनन्तरं संख्या चित्वा हरित बटन नुदतु। भवान कॉल इतिहासं अनेन द्रष्टुं शक्यते। प्रथमः स्टैंड बाय मोड इत्यस्मिन् मेनू इति नुदतु। स्मार्टफोन सति फोन आइकॉन उपरि नुदतु। तदा कॉल रजिस्टर, कॉल इतिहास, कॉल लॉग इति वा चिनोतु। अनन्तरं एषः प्राप्त कॉल, विमोचित कॉल, डायल कॉल वा इत्यस्य टैब त्रयं दर्शयति। यस्य टैब द्रष्टुम् इच्छति तस्मिन् उपरि नुदतु। एषः भवन्तं कृत कॉल सूची समयेन अथवा तिथ्या सह दर्शयति। स्मार्टफोने सति सर्वे कॉल एकस्मिन् सूच्यां दृश्यते। हरितः तीर प्राप्त कॉल इत्यस्य, नील तीर डायल कृतः कॉल इत्यस्य अथवा चलदूरभाषयन्त्रे ध्वनि स्तरं निम्नरीत्या अनुकूलं कुर्मः। सर्वप्रथमं चलदूरभाषयन्त्रस्य मुख्यपटले मेन्यू इति पिञ्जः नुदतु। तदा विकल्प मेन्यूं प्रति गत्वा सेटिंग स्थले नुदतु। तदा सेटिंग मेन्यूतः साउंड ऑडियो विकल्पं चिनुत। तदा साउंड मेन्यू स्थले वॉल्यूम विकल्पं अन्वीक्षयेत्। रिंग एंड रिंगटोन स्थले वॉल्यूम कंट्रोल मिलिताः। अन्ते स्पीकर विकल्पे चित्वा कीपैड अधोपरि कृत्वा वॉल्यूम लेवल निर्धारयेत्। भवतः चलदूरभाषयन्त्रे ध्वनि नियंत्रक पिञ्जाः बहिः स्थिताः, केवलं इतस्ततः नोदयित्वा ध्वनेः प्रबलतया नियन्त्रिता जाता। अहं भवतः मित्रस्य अमितस्य चलदूरभाषयन्त्र संख्यां नाम च समाविष्टमिच्छामि। अहं कथं कर्तुं शक्नोमि? भवान नूतन संपर्कम एवम प्रकारेण कर्तुं शक्नोति। यदा चलदूरभाषयन्त्रं स्टैंड बाय मोड स्थित्यां स्थितः तदा मेनू नुदति। स्मार्टफोन यदि भवति चेत् तदा फोन आइकन स्थले टैप प्रददातु। तदा मेनू विकल्पे स्वफोन इत्यस्य बुक स्थले गच्छतु। इदं गृहपटले चलदूरभाषयन्त्रस्य एकं चित्रं अथवा शब्द फोन फोन बुक संपर्कात् दर्शयिष्यति। अधुना उपलब्धेषु विकल्पेषु न्यू कॉन्टैक्ट इत्यस्य चयनं कुरु। प्रथमं यं संख्यां संपर्क कर्तुम् इच्छसि तस्य संख्या एरिया कोड पटले दृश्यमाने पत्रे पूरयतु। स्मार्टफोन यंत्रे नंबर पैड अंकं टंकयतु।
एड टू कॉन्टैक्ट स्थले टैप इति ददातु तदा क्रिएट न्यू अकाउंट प्रति गच्छतु। तदा आवेदनपत्रात् उपयुक्त स्थानेषु निजमित्रस्य प्रथम अन्तिमं नाम लिखतु। तदा तं संरक्षयितुं सेव एड टू कॉन्टैक्ट पिञ्जः नुदतु। अधुना नूतन संपर्क भवतां फोनयंत्रे संपर्कं भविता। फोनयंत्रे पूर्वं संरक्षित संपर्के विवरणे एडिट कर्तुं संपर्क नाम चित्वा एडिट चित्वा सेव कुरु। अधुना अहं भवतां शिक्षयामि यत् संदेशाः कथं प्रेषयितुं शक्नुमः। स्टैंडबाय मोड स्थले मेनू इति नुदतु। तदा संदेश सेवा, तदा संदेश लेखनम्, तदा संदेश विरचनम् चिनुत। एकस्मिन् स्मार्टफोन यंत्रे गृहपटले मैसेजिंग आइकन अन्वेष्य टैप इति प्रददातु। संदेशानां सूची समागमिष्यति। संदेशं विरचयतु, संदेशं लिखतु। स्मार्टफोन यंत्रे राइट मैसेज इति संकेते टैप इति प्रददातु। टेक्स्ट पेटिकायां संदेशं लिखतु। चित्रं किंवा केषुचित् विकल्प चिनुत। तदा इन्सर्ट ऑब्जेक्ट इति नुदतु। स्क्रॉल कृत्वा अधः इष्ट पिक्चर ऑब्जेक्ट आयान्तु। तदा व्यू, तदा इन्सर्ट नुदतु। प्रदत्त स्थाने प्राप्तकर्तुः संख्या लिखतु। अथवा यदि भवान् सुरक्षित संपर्कं संदेश प्रेषयितुम् इच्छति तर्हि फोन बुक इत्यत्र नुदतु। संपर्कं चित्वा ओके इति नुदतु। स्मार्टफोन यंत्रे प्राप्तकर्तुः नाम्नः केचन अक्षराणि टू इति स्थाने लिखतु। भवान् पश्यतु यत् कॉन्टैक्ट बुक स्थलात् नाम सूची प्रकटयिष्यति। इष्टनामोपरि टैप इति प्रददातु। प्रेषयतु इति स्थले नुदतु। टैप इति प्रददातु। प्राप्तकर्तारं मैसेज संदेशः प्रेषयितुं शक्नुमः। मुख्य सूच्यां परावर्तयितुं समाप्त अथवा निरस्त स्थले नुदतु। भवान् निज संदेशं एवं प्रकारेण लेखितुं शक्नोति। यदा भवान् संदेशं प्राप्यति तर्हि भवान् गृहपटले सर्वोपरि पत्रावरणस्य चिह्नं द्रक्ष्यति। गृहपटले एकस्मिन् पेटिकायां एकं मैसेज रिसीव्ड इति लेखनं द्रक्ष्यति। नूतन संदेशं द्रष्टुं शो अग्रजे किं वयं चलदूरभाषयंत्रद्वारा अन्तर्जालस्य प्रयोगं कर्तुं शक्नुमः? अवश्यं रोहन, त्वं कर्तुं शक्नोति। इदं तु बहु शोभनम्। चलदूरभाषामाध्यमेन अन्तर्जालस्य प्रयोगं कर्तुं वयं किं कर्तव्यम्? चलदूरभाषयंत्रमाध्यमेन अन्तर्जालस्य प्रयोगार्थं भवान् इदं कर्तव्यम्। एकस्मिन् चलदूरभाषयंत्रम् इंटरनेट एक्सेस इत्यस्य उपयोगं समर्थितम्। एकं मोबाइल फोन सेवा या डाटा संचरणस्य समर्थनं करोति, यथा 2G, 3G, वाईफाई इति। फोन माध्यमेन अंतरजाल प्राप्तुं डेटा सेटिंग समं चलदूरभाष सर्विस प्रोवाइडर तः एकं लेखांकनम्। बहवः मोबाइल फोन विवरणानि अकाउंट सेटिंग साकं समायान्ति। यदि नैव वर्तते तर्हि सेवा प्रददातुः उपभोक्ता सेवा केन्द्रतः संपर्कं साधनीयम्। भवान् स्वे स्मार्टफोन यंत्रे मोबाइल अंतरजाल सेवा एवं प्रकारेण स्थापयितुं शक्नोति। प्रथमे त्वं स्मार्टफोने सेटिंग मेन्यू इति नावत्रिः। स्मार्टफोन यंत्रेषु एप्स मेन्यू इत्यस्य सेटिंग आइकन माध्यमेन अथवा यदा कदा नोटिफिकेशन बार माध्यमेन कर्तुं शक्यते। सेटिंग मेन्यू इत्यस्मिन् स्थले भवान् वायरलेस नेटवर्क सेटिंग्स अन्वेषण आवश्यकता भवति। बहुषु उपकरणेषु मोर अथवा मोर सेटिंग्स पिञ्जं नुदतु। यदा वायरलेस अंतर्जाल सेटिंग पूरिता तदा अंतर्जाल वाईफाई अंतर्जालतः चलदूरभाषयंत्रं योजयितुं शक्यते। वाईफाईतः संपर्क कर्तुं निम्नपदानि अनुसरेत्। प्रथमं सेटिंग विकल्पात्
अथवा नोटिफिकेशन मेनू इत्यत्र वाईफाई पिञ्जं नोदयित्वा वाईफाई विकल्पं चालयेत्। तदा भवान् समुपलब्ध इंटरनेट जालानां सूची समागमिष्यति। यदि वाईफाई पूर्वमेव सेव इति सुरक्षितम् अस्ति तर्हि स्वयमेव भविष्यति, अन्यथा वाईफाई अन्तर्जालं चिनुत। गुप्त संख्यायाः आवश्यकता भवेत् चेत् इंटर कुरु कनेक्ट इति नुदतु। एतदर्थं इंटरनेट ब्राउजर सेवायाः उपयोगं कुरु। एतादृशी सेवार्थं मोबाइल नेटवर्क योजयितुं प्रथमं वायरलेस अंतर्जाल विकल्पे मोर सेटिंग्स इति विकल्पं चिनुत। मोबाइल नेटवर्क स्थले नुदतु, तत्र मोबाइल डाटा चेक बॉक्स इत्यमुं, कीपैड आधारितेषु चलदूरभाषयन्त्रेषु अपि सरलतया इंटरनेट सेवायाः उपयोगं कर्तुं शक्नुमः। प्रथमं मेनू इत्यत्र गमय, तदा इंटरनेट चिनुत। तदा गृहपृष्ठस्य चयनं कृत्वा 0 इति पिञ्जं किञ्चित् कालान्तरं नुदतु। तदा वेब एड्रेस नुदतु, गो टू एड्रेस इत्यस्य चयनं कुरु। तदा एड्रेस इंटर कुरु, सम्यक् अस्ति इत्यस्य चयनं कुरु। वेब अन्वेष्टुं यदि भवान् प्रथमवारं सर्च करोति तर्हि सर्च इत्यस्य चयनं कुरु, विषयं पञ्जीकारयेत्। सर्च इत्यस्य चयनं मम चलदूरभाषयन्त्रे आकाशवाणी वर्तते, अहं तं कथं श्रोतुं शक्नोमि? आकाशवाणीं श्रोतुं प्रथमं स्टैंड बाय मोड स्थले मेनू इति नुदतु। तदा मीडिया आकाशवाणी चिनुत। स्मार्टफोन इत्यत्र मेनू स्थले रेडियो आइकन पिञ्जं नुदतु। तदा फोन यंत्रं संगत हैंडसेट समं योजयतु, इदं एंटीना सदृशं कार्यं करोति। ऑटोमेटिक मैनुअल ट्यूनिंग विकल्पं चित्वा रेडियो चैनल चित्वा रेडियो चैनल इति चिनुत। चैनल सेव कुरु विकल्पं चित्वा सुरक्षितं कुरु। अधोपरि स्क्रॉल कृत्वा वॉल्यूम स्थापयेत्। रेडियो पिहितार्थं विकल्पं तदा पिहितं कृत्वा टैप इति प्रददातु। अहं भवतां वक्तुमिच्छामि यत् रेडियो यंत्रे गीतं कथं श्रोतुं शक्नुमः। प्रथमं स्टैंड बाय मोड स्थले मेनू इति नुदतु। फोन यंत्रे समुपलब्ध एप्लीकेशन विवरणं द्रष्टुं मल्टीमीडिया मेनू इति उद्घाटयतु। म्यूजिक एप्लीकेशन मीडिया गैलरी रूपेण प्रदत्तम्। तदा म्यूजिक किं वा साउंड इत्यस्य चयनं कुरु। निज मीडिया प्लेयर स्थले समुपलब्ध गीतानि ब्राउज इति कुरु। तेषु निज डिवाइस ध्वनितुम् एकं चिनुत। गीतं रोद्धुम् अथवा पुनः ध्वनितुम् प्ले किं वा पॉज प्ले इति नुदतु। एकमेव पिञ्जः प्ले पॉज इति कार्यं करोति। म्यूजिक प्लेयर स्थलात् निष्कासनार्थं वामहस्ते रक्तपिञ्जं नुदतु। स्मार्टफोन यंत्रे पॉज पिञ्जोपरि टैप इति। अत्र केचन विधयः चलदूरभाषयन्त्रात् छायाचित्राङ्कनां कथं गृहीत्वा। प्रथमं स्टैंड बाय मोड स्थित्यां मेनू इति नुदतु। मीडिया चित्वा कैमरा इति चिनुत। स्मार्टफोन यदि भवति चेत् कैमरा आइकन अन्विष्य टैप इति नुदतु। डिस्प्ले स्क्रीन पटलम् व्यू फाइंडर रूपेण प्रयोगं कुरु। अधोपरि कर्षित्वा जूम इन जूम आउट कर्तुं शक्यते। स्मार्टफोन यंत्रे निज अंगुल्यः प्रसार्य संकुच्य वा पटलं लघु अथवा विस्तृतं बृहत् वा कर्तुं शक्नुमः। छायाचित्रं संग्रहणार्थं सेलेक्ट इति पिञ्जं नुदतु। स्मार्टफोन यंत्रे कैमरा आइकन अन्विष्य तत्र टैप इति दत्त्वा छायाचित्रं गृहीतम्। सेव पिञ्जं नोदयित्वा छायाचित्रं सेव इति कुरु। स्मार्टफोन यंत्रे छायाचित्रं स्वयमेव एल्बम गैलरी इति स्थले संगृहीतम्। एते केचन विधयः यैः वीडियो रिकॉर्डिंग कर्तुं शक्नुमः। मेन्यूं प्रति गत्वा वीडियो
छायांकनस्य अथवा कैमरा इत्यस्य चयनं कुरु। यदि स्मार्टफोन भवेत् चेत् कैमरा आइकन संकेतोपरि टैप इति ददतु, तदा पटल प्रदर्शने व्यू फाइंडर रूपेण प्रयोगं कुरु। जूम इन जूम आउट कर्तुं स्क्रॉल इति कुरु। स्मार्टफोन यंत्रे निज अंगुलीयभ्यः पटलस्य आकारं लघु किं वा बृहत् कर्तुं शक्यन्ते। रिकॉर्डिंग चालनार्थं रिकॉर्डिंग इति चिनुत। स्मार्टफोन यंत्रे पटले प्रदत्त लघु रक्त आइकन इत्यत्र टैप इति प्रददातु। रिकॉर्डिंग स्टॉप इति स्टॉप बटन नुदतु। स्मार्टफोन यंत्रे रक्त आइकन स्थले टैप इति प्रददातु। स्मार्टफोन यंत्रे एल्बम गैलरी स्वयमेव संरक्षति। मोबाइल फोन स्मार्टफोन यंत्रयोः तीव्र गणनार्थम् उपयुक्ताः। कथम् एषः संभवः? कैलकुलेटर द्वारा कैलकुलेट प्रयोगं केचन विधयः। प्रथमं स्टैंडबाय मोड स्थित्यां मेन्यू इति नुदतु। ऑर्गनाइजर कैलकुलेटर इत्येतयोः चयनं कुरु। स्मार्टफोन यंत्रं भवेत् चेत् कैलकुलेटर आइकन मेन्यू स्थले अन्वेष्य तत्र टैप इति प्रददातु। चल दूरभाषयंत्रस्य संख्या पैड इत्यस्य प्रयोगं कृत्वा लिखतु। तदा योजनार्थं न्यूनीकरणे द्विगणं करणार्थं अथवा भागकार्यस्य चयनं कुरु। तदा द्वितीय अंकं लिखतु। उत्तरं अधिगन्तुं सम इत्यस्य। धन्यवाद अग्रजे, भवती मां चलदूरभाषयंत्र विषये बहु शिक्षितवती। मह्यं टैबलेट यंत्रम् अपि बहु रोचते। किं भवती तस्मिन् विषये वक्तुं शक्नोति? अवश्यं रोहन, अधुना वयं टैबलेट विषये जानीमः। टैबलेट संगणकस्य लघु अधिक प्रबन्धनीयं वर्तते। तानि विद्युत् प्रणाली युतानि यंत्राणि सन्ति, येषु सूचनानाम् अधिगन्तुं प्रोसेस कर्तुं स्पर्श इनपुट सदृश प्रयोगं कुरु। टैबलेट यंत्रे ऑपरेटिंग सिस्टम वर्तते, यं ग्राफिकल यूजर इंटरफेस उपलब्धं एप्लीकेशन च चालयितुं शक्नुमः। टैबलेट इत्यस्य सुख्यात ऑपरेटिंग सिस्टम एंड्रॉयड विंडोज iOS एते वर्तन्ते। टैबलेट मुख्यतया भागद्वये विभक्तम्, फोन सुविधायुतम्, फोन सुविधा विनैव च। यत्र कॉल सुविधा भवति तत्र सिम कार्ड इत्यस्य कृते स्थानं भवति। भवान् कॉल कर्तुं प्राप्तुं संदेश प्रेषणे च सिम कार्ड तथा च मोबाइल फोन आवश्यकता भवति। यत्र कॉल सुविधा न भवति तत्र सिम कार्ड कृते स्लॉट नैव भविष्यति, परं अन्याः विशेषताः तुल्याः भवन्ति। तदापि भवान् इंटरनेट प्रयोगात् कॉल कर्तुं समर्थं भविष्यन्ति। चलतु अधुना टैबलेट इत्यस्य केचन विशेषताः जानीमः। अधिकाः टैबलेट इत्यस्य प्रयोगः निम्न उद्देश्यार्थं प्रयुज्यन्ते। कॉल कर्तुं, कॉल प्राप्तकर्तुं च, संदेश प्रेषयितुं, गीतं श्रोतुं च, छायाचित्राणि वीडियो निर्माणार्थं, वीडियो द्रष्टुं, ई पुस्तकानि पठनार्थं, इंटरनेट चालनार्थं, ईमेल प्रेषणार्थं प्राप्तकर्तुं च, म्यूजिक फोटो वीडियो अन्यैः सह आदान प्रदानम्। निम्नरीत्या टैबलेट यंत्रे म्यूजिक श्रोतुं शक्नुमः। एप्लीकेशन मेनू इत्यत्र गच्छतु। तदा म्यूजिक टैप दत्त्वा पार्श्व पृष्ठ प्रांगण संगीत इंटरफेस इत्यमुम इंटर कुरु। अधुना भवान म्यूजिक फाइल सूच्याम एल्बम कलाकर्तुम गीत प्लेलिस्ट शैल्याम उचितम विकल्पम चित्वा विभक्तम कुरु। तदा गीतानाम एक निमेषार्थम नुदतु, टैप ददतु, तदा विकल्प मेन्यू प्रकटयिष्यति। तदनंतरम प्ले ऐड टू प्ले लिस्ट शॉप फॉर आर्टिस्ट डिलीट सर्च विकल्पेषु किमपि एकं चिनुत। तदा प्ले टैब दत्त्वा पार्श्व संगीत इंटरफेस इत्यमुं कृत्वा श्रोतुं गीतोपरि टैप इति ददातु। निम्नरीत्या टैबलेट यंत्रे छायाचित्रं ग्रहीतुं शक्नुमः।
एप्लिकेशन मेनू इत्यत्र गत्वा कैमरा आइकन टैप दत्वा कैमरा इंटरफेस इत्यमुम इंटर कुरु। तदा फोटो मोड चयनार्थम टैप इति ददातु। कैमरा यंत्रम विषयम प्रति केंद्रितम कुरु। ऑटो केंद्रम सक्रिय कर्तुम पटले कस्याम अपि स्थानम स्पर्शम कुरु। छायाचित्रम गृहीतुम अंगुली स्थापयतु। टैबलेट इत्यतः वीडियो रिकॉर्ड कर्तुम एप्लिकेशन मेनू इत्यत्र गच्छतु। कैमरा आइकन इत्योपरि टैप दत्वा कैमरा इंटरफेस इत्यमुम इंटर कुरु। तदा वीडियो मोड चित्वा फोटो मोड स्थित्याम रुच्यनुसारं टैप इति नुदतु। कैमरा इत्यमुम विषयं प्रति केंद्रितं कुरु। टैप दत्वा रिकॉर्डिंग प्रारभतु। रिकॉर्डिंग प्रदातुम टैप इति ददातु। छायाचित्राणि रिकॉर्ड वीडियो विनष्टुम एते चरणाः सन्ति। छायाचित्रं वीडियो वा भवान् विनष्टुम इच्छति तं अन्वीक्षयेत्। ट्रैश आइकन द्रष्टुम पटले टैप इति प्रददातु। छायाचित्रं वीडियो वा विनष्टुम इत्यत्र टैप इति ददातु। भवान् छायाचित्रं वीडियो वा एवं प्रकारेण द्रष्टुम शक्नोति। प्रथमं एल्बम अन्विष्य तत्र टैप इति प्रददातु। तदा यं छायाचित्रं वीडियो वा द्रष्टुम इच्छसि तत्र टैप इति प्रददातु। अग्रे सर्तुं वामहस्ते कर्षतु। पृष्ठतः छायाचित्रं वीडियो वा द्रष्टुं दक्षिणहस्तं प्रति कर्षतु। वीडियो द्रष्टुं निम्न अनुसरेत्। मेनुतः पिक्चर अथवा एल्बम टैप इति उद्घाटयतु। अधुना ग्रिड व्यू लिस्ट व्यू इत्येतयोः प्रयोगं कृत्वा यं वीडियो अंकनं द्रष्टुम् इच्छति तं उद्घाटय। अभीष्ट वीडियो स्थाने टैप इति ददातु। यदि प्लेबैक नियंत्रिताः नैव भवेत् तर्हि तान् द्रष्टुम् पटले टैप इति ददातु। वीडियो अवरोद्धुम् निम्न पदानि सन्ति। यदा वीडियो प्रचलति तदा प्लेबैक नियंत्रणं द्रष्टुम् पटले टैप इति ददातु। तदनन्तरं वीडियो अवरोद्धुम् चालयितुं वा पॉज अथवा रीस्टार्ट इत्यत्र टैप इति नुदतु। वीडियो पृष्ठे अथवा द्रुततया अग्रेसरणार्थं निम्न पदानि वर्तन्ते। वीडियो प्रचालन समयावधौ प्लेबैक नियंत्रणं कर्तुं पटले टैप इति ददातु। तदनन्तरं वीडियो तीव्रतया अग्रे सरतुं प्रोग्रेस बार मार्कर इत्यमुं दक्षिणहस्ते पृष्ठे गन्तुं च वामहस्तं प्रति कर्षय। टैबलेट यन्त्रे ई बुक इति पुस्तकं पठितुं प्रथमं टैबलेट यन्त्रे इंस्टॉल कृत्वा डिफॉल्ट बुक रीडर इत्यत्र गच्छतु। तदा बुक रीडर आइकन स्थले टैप इति ददातु। तदनन्तरं पूर्व इंस्टॉल विहितेषु पुस्तकेषु इच्छत पुस्तकं चिनुत। तदा पुस्तक मया श्रुतं यत् टैबलेट यन्त्रात् ईमेल प्रेषयितुम् अधिगन्तुं वा शक्नुमः। आम् रोहन, टैबलेट यन्त्रे इंस्टॉल विहित एप्लिकेशन स्थलेषु प्रयोगं कृत्वा सर्वे पॉप अप IMAP ईमेल सूचनानां उपयोगं ईमेल प्रेषण प्राप्तुं च कर्तुं शक्नुमः। चलतु अधुना टैबलेट यंत्रे ईमेल लेखितुम के विधयः वर्तन्ते तेषां विषये जानीमः। मेनू स्थाने इंटरनेट ब्राउजर इत्येतयोः आइकन स्थाने नुदतु। एकं विंडो पटलं समागमिष्यति यस्य शीर्षे एकं क्षैतिज बार आगमिष्यति यस्य ईमेल सेवा प्रदातुः उपयोगं कर्तुम अर्हति तस्य URL पञ्जीकारयेत्। उदाहरणार्थं www.gmail.com प्रदत्त स्थाने यूजर नेम पासवर्ड इति गुप्त संख्याक्रमं अंकयतु। साइन इन इति टैप ददातु। अत्र पृष्ठे कंपोज साइट न्यू इत्यत्र टैप इति नुदतु। नूतन विंडो पटले सेवायाम इत्येतयोः क्षेत्रे प्राप्तकर्तुः ईमेल आईडी इति नुदतु। विषयक्षेत्रे विषय पञ्जीकारयेत्। अन्तरे रिक्तस्थाने सन्देशं पञ्जीकारयतु।
तदनन्तरं सेंड आइकन इत्यत्र नुदतु। प्राप्त ईमेल पठितुं प्रथमं यदैव भवतां चलदूरभाषयन्त्रे ईमेल आयास्यति तदा पटलोपरि एकं चिह्नम् आयास्यति। आइकन दृष्टुं पटलम् अधः कृष्ट्वा यथाक्रमं मिनु इत्यत्र ईमेल प्रेषणकर्तुम् आइकन इत्यत्र गमय। अधुना आइकन टैप नुदतु। पटले भवतः मेल इनबॉक्स उद्घाटयिष्यति। ईमेल स्थले टैप इति नुदतु। तम् वयं कस्यामपि विवरणं टैबलेट यंत्रे कथम् अन्वीक्षयेत्? टैबलेट यंत्रे विवरणं फोल्डर विवरणं अन्वेष्टुं द्वौ विधयः वर्तेते। भवान् टैबलेट यंत्रे स्थापितस्य फाइल मैनेजर इत्यस्य प्रयोगं कुरु किं वा पृष्ठपटले फाइल मैनेजर इत्यस्य प्रयोगं कृत्वा गृहपृष्ठे फाइल मैनेजर फाइल ब्राउजर ऐप अन्वीक्षयेत्। तदा तत्र टैप इति नुदतु। सर्वोपरि माय फाइल प्रदर्शयिष्यते। सूचितः वांछित फाइल फोल्डर इत्यमुम् अन्वीक्ष्य उद्घाटनार्थं टैप इति नुदतु। सर्च इंजन इत्यस्य प्रयोगं कृत्वा गृहपटले मैग्निफाइंग ग्लास सदृश्यमाणे सर्च इति आइकन संकेतम् अन्वीक्षयेत्। तत्र टैप इति नुदतु येन एकं नूतन विंडो प्रकटयिष्यति। भवान् द्रक्ष्यति यत् क्षैतिज टैप पिञ्जं सर्च लेखिष्यति। तत्र या सूचना अन्वेष्टुम् इच्छसि तत्र अभिज्ञान शब्दं लिखतु। ऑनलाइन सर्च इति पिञ्जः परिणाम पटले समागमिष्यति। इदम् उद्घाटनार्थम् वयं टैबलेट यंत्रतः संदेशः कथं प्रेषयितुं शक्नुमः? टैबलेट यंत्रात् संदेश प्रेषयितुं निम्न पदानि अनुसरेत्। गृहपृष्ठे मैसेजिंग आइकन अन्वीक्षयेत् अथवा मिनु आइकन इत्यत्र टैप नुदतु। सर्वेषु एप्लीकेशन स्थलेषु मैसेजिंग आइकन अन्वीक्षयेत्। मैसेजिंग आइकन इत्यत्र टैप नोदयित्वा भवान् प्राप्त संदेशानां सूची द्रक्ष्यति। राइट न्यू आइकन अन्विष्य पटले एकेन चिह्नेन समं योजन चिह्न द्वारा प्रदर्शयिष्यते। तत्र टैप नुदतु। टू स्थाने प्राप्तकर्तुः नाम्नः केचन शब्दाः लिखतु। कॉन्टैक्ट बुक स्थलात् केचन नाम्नः सूची द्रक्ष्यति। अभीष्ट नामोपरि टैप नुदतु। तत् नाम टू स्थले आवर्तयिष्यति। राइट मैसेज स्थले टैप इति नुदतु। स्व संदेशं लिखतु। संबद्ध आइकन टैप इति नुदतु। भवान् फाइल विवरणं छायाचित्रं म्यूजिक फाइल स्व संदेशेन समं योजयितुं शक्नोति। सेंड आइकन स्थले टैप इति नुदतु। भवतः संदेशः प्रेषयिष्यते। एवं प्रकारेण प्राप्त संदेशः पठितुं शक्नोति। यदा भवान् संदेशं प्राप्स्यति तदा पटले मैसेजिंग आइकन समागमिष्यति अथवा गृहपृष्ठस्य मैसेजिंग आइकन स्थले एकं अंकं प्राप्स्यते यं प्राप्त नूतन संदेशानां संख्या दर्शयिष्यति। तत्र टैप इति नुदतु। मैसेजिंग विंडो समागमिष्यति। तत्र प्रदत्त संदेशानां सूची आगमिष्यति। यः संदेशः भवान् पठितुम् इच्छति तत्र नुदतु। वयं टैबलेट द्वारा इंटरनेट कथं चालयितुं शक्नुमः? चलदूरभाषयन्त्रसदृश टैबलेट द्वारा इंटरनेट प्रकारद्वयं चालयितुं शक्यन्ते। प्रथमं वाईफाई समं योजयित्वा टैबलेट वाईफाई निम्नरूपेण योजितुं शक्यते। प्रथमं भवान् निज टैबलेट यंत्रस्य सेटिंग मेनु स्थले गच्छतु। वाईफाई विन्यासं कॉन्फिगरेशन चित्रे प्रदत्तम्। भवान् उपलब्ध इंटर नेटवर्क सूची द्रक्ष्यति। भवान् वाईफाई नेटवर्क चित्वा अग्रे सरतु। यदि गुप्त संख्याक्रमस्य आवश्यकता भवेत् चेत् पासवर्ड पंजीकारयेत्। कनेक्ट इत्यत्र नुदतु। इंटरनेट ब्राउजर इत्यस्य प्रयोगं कृत्वा इंटरनेट चालयतु। भवान् टैबलेट यंत्रं चलदूरभाषयंत्र नेटवर्क द्वारा इंटरनेट समं योजयितुं शक्यते। एतदर्थं विधीयसि। प्रथमं इदं सुनिश्चितं वर्तते यत् भवतां टैबलेट यंत्रे मोबाइल नेटवर्क युतं सिम कार्ड वर्तते।
तदा टैबलेट द्वारा इंटरनेट योजयतु नोटिफिकेशन बार संकेतम अधः क्रष्टुम मोबाइल डाटा विकल्पम चयनम कुरु। भवान वायरलेस नेटवर्क विकल्पे मोर सेटिंग इत्यत्र गन्तुं शक्नोति। मोबाइल नेटवर्क इत्यत्र नुदतु यत्र भवान मोबाइल डाटा चेक पेटिकाम नोदनानन्तरं भवतः टैबलेट अग्रजे किम टैबलेट यंत्राणि फोन रूपेणापि प्रयुक्तम अर्हन्ति कथं कर्तुं शक्नुमः। यदि यंत्र पिहितं भवेत् तदा तस्य सिम कार्ड स्लॉट स्थले योग्य GSM सिम कार्ड स्थापन आवश्यकता भवति। पश्यामः यत् टैबलेट तः फोन कॉल कर्तुं शक्नुमः। गृहपृष्ठे रिसीवर आइकन टैप कुरु। भवान यदि कॉल कर्तुम इच्छति तर्हि संख्या नुदतु। रिसीवर आइकन इत्यत्र टैप इति ददातु। तदनन्तरं सः संपर्कयति। संभाषण कर्तुम शक्नोति। यदि भवान संपर्क पुस्तिका संपर्क साधयितुम इच्छति तः तर्हि निम्न पदानि अनुसरेत। प्रथमं टैबलेट यंत्रस्य फोन बुक संपर्क सूच्यां गमय। तदा तम नाम अन्वीक्षयेत् येन समं संभाषितुम इच्छति। तदनन्तरं संपर्क कर्तुम नामोपरि टैप इति ददातु। तदा संपर्क कर्त्रा सह तस्याः संख्यायाः टैप ददातु। तदा संपर्कं योजनावार्ता कुरु। चलतु अहं भवान टैबलेट यंत्रस्य अन्य विशेषताः विषये वदामि। किम सत्यम्? टैबलेट यंत्रे अनेकाः भाषाः संचिताः। या इच्छति ता भाषा चिनोत। प्रथमं एप्लीकेशन मेनू इत्यत्र सेटिंग टैप दत्वा सूचीतः भाषा एंटर कुरु। तदा भाषायां भवान भाषानां सूची द्रक्षति। तदनन्तरं भाषायां टैप दत्वा भाषा शीघ्रमेव सेट भविता। अत्रैव भवान कीबोर्ड इत्यस्य भाषा चेतुं शक्नोति। तिथि समय निर्धारयितुं निम्न पदानि अनुसरेत। एप्लीकेशन मेनू स्थाने सेटिंग टैप ददातु। सूचितः तिथि समयं चिनुत। ऑटोमेटिक इत्यमुं चिनुत येन तिथि समय स्वतः एव नेटवर्क प्रयोगं कृत्वा सुव्यवस्थितं कुरु। ऑटोमेटिक निरस्तं कृत्वा व्यवस्थितं कुरु। अग्रजे किं भवति माम टैबलेट यंत्रे एप्लीकेशन इंस्टॉल करणं शिक्षयामि? आम अवश्यं। एप्लीकेशन ऐप टैबलेट इत्यस्य प्रमुख विशेषता भवति या भवतां सेवानां प्राप्तुं कार्यं सुकरं करोति। याः भवतां सेवा प्राप्तुं बहु सुकरं कर्तुं शक्यते। प्रथमं टैबलेट यंत्रस्य मेनू विकल्पे गमय। तदा मेनू इति स्थले प्ले स्टोर विकल्पं चिनुत। दृश्यमानेषु विकल्पेषु कस्यामपि एकं चिनुत। यदि एप्लीकेशन निशुल्क नास्ति तर्हि केवलं इंस्टॉल पिञ्जं नुदतु। भवतां टैबलेट यंत्रं स्वतः एप्लीकेशन सुविधां डाउनलोड इंस्टॉल करिष्यति। यदि ऐप इत्यस्य मूल्यं वर्तते तर्हि एकं क्रयं कुरु इति पिञ्जं दृष्ट्वा तं नोदय। तदा पॉप अप इति पेटिका उद्घाटयिष्यति। तत्र प्रश्नः भविष्यति यत् किं भवान ऐप क्रेतुम् इच्छति। आम हा विकल्पं चित्वा पुष्टेः अनन्तरं क्रेडिट कार्ड डेबिट कार्ड इत्यनयोः सूचना धन प्रदान विवरणं प्रपूर्ण आवश्यकता भविता। तदा एप्लीकेशन निष्कासनार्थं पटले आगतानां निर्देशानां पालनं कर्तव्यम्। रोहन अधुनावधिं केवलं इदमेव अलम् किं मोबाइल टैबलेट विषयं रुच्युत्पादकं नेटवर्क अवर्तत? आम अवश्यम् अवर्तत। अग्रजे बहु धन्यवादः। अधुना अहम् एतयोः विषये बहु ज्ञातम्। इयं कापि समस्या नास्ति। अधुना वयं रुच्युत्पादक गतिविधिषु भागं गृहामः।